नमस्सर्वेभ्यः सुस्सायं च। अद्य किञ्चित् प्रमाणविचारं कुर्मः। प्रा उपसर्गपूर्वकं मा धातोः करणे ल्युट् प्रत्यये कृते सति प्रमाणशब्दः सिद्धः भवति, यस्य अर्थः प्रमायाः अर्थात् ज्ञानस्य करणं साधनं वा वर्तते। यथा च तर्कभाषाकारेण प्रमाणं लक्षितं प्रमाकरणं प्रमाणम् इति। अर्थात् प्रमायाः करणं प्रमाणम् इति उच्यते। कार्यं प्रति यत् असाधारणं कारणं भवति तत् करणम् इति कथ्यते। यथा दण्डः खडं प्रति असाधारणं कारणं। तर्कसङ्ग्रहस्य न्यायबोधिनी टीकाकारेण असाधारणम् इत्थं परिभाषितम्। असाधारणत्वञ्च कार्यत्वातिरिक्तधर्मावच्छिन्न कार्यतानिरूपितकारणताशालित्वम् इति। कार्यत्व अतिरिक्तः खडत्वादिरूपः धर्मः तदवच्छिन्नकार्यता खडे तन्निरूपिता कारणता दण्डे वर्तते। अतः खडं प्रति दण्डः असाधारणं कारणं भवति। कारणं कार्यनियतपूर्ववृत्तिकारणम् इति कारणं परिभाषितम्। अर्थात् यत् कार्यात् पूर्वं निश्चितरूपेण विद्यमानं भवति तत् कारणम् इत्युच्यते। यथा खडकार्यात् पूर्वं निश्चितरूपेण दण्डस्य विद्यमानत्वं। कार्यं यस्य पूर्वम् अभावः भवति तस्य अभावस्य प्रतियोगिधर्मः अर्थात् विरुद्धधर्मः कार्यम् इति। यथा परिभाषितं तर्कसङ्ग्रहे कार्यं प्रागभावप्रतियोगी इति। यथा खडस्य उत्पत्तेः पूर्वं खडस्य अभावः भवति, अतः खडः तस्य प्रागभावस्य प्रतियोगी अस्ति, अतः खडः कार्यं वर्तते। प्रमा तु यथार्थः अनुभवः भवति। यथोक्तं तर्कभाषायां यथार्थानुभवः प्रमा इति। अर्थात् अयथार्थभिन्नः तर्कसंशयविपर्ययादिभिन्नः अनुभवः प्रमा इति उच्यते। चिन्तामणिकारेण गङ्गेशोपाध्यायेन तद्वति तत्प्रकारक अनुभवः प्रमा इति प्रमायाः लक्षणं स्वीकृतम्। तर्कसङ्ग्रहकारेण श्रीमद् अन्नंभट्टेनापि तद्वति तत्प्रकारको अनुभवो यथार्थः सा एव प्रमा इत्युच्यते इति प्रमा परिभाषिता। अर्थात् यत्र यत् वस्तु अस्ति तत्र तस्यैव वस्तुनः अनुभवः प्रमा इति। यथा रजतत्वं रजते भवति, अतः रजते रजतत्वस्य प्रतीतिः भवति। मनुष्यत्वं मनुष्ये भवति, अतः मनुष्ये मनुष्यत्वस्य प्रतीतिः भवति। तत्र रजतविशेष्यक रजतत्वप्रकारक अनुभवः वर्तते, अतः इयं प्रमा वर्तते। मनुष्यविशेष्यक मनुष्यत्वप्रकारक अनुभवः वर्तते, अतः इयं प्रमा वर्तते। एवं ज्ञानं प्रमितिः विद्या यथार्थानुभवः इत्यादयः शब्दाः प्रमायाः पर्यायाः वर्तन्ते। प्रमायाः यत् साधनं करणं वा भवति तत् प्रमाणम् इति कथ्यते। अर्थात् यद्द्वारा प्रमायाः ज्ञानस्य वा ग्रहणं प्राप्तिः वा भवति तत् प्रमाणम् इति कथ्यते। तर्कसङ्ग्रहे यथार्थानुभवः प्रमा चतुर्विधः प्रतिपादितः।
प्रत्यक्षानुभवः, अनुमित्यनुभवः, उपमित्यनुभवः, शाब्दानुभवश्च। पुनः एतेषां चतुर्णामपि अनुभवानां चत्वारि करणानि अर्थात् प्रमाणानि प्रतिपादितानि। प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः चेति। इमानि एव यथार्थानुभवस्य प्रमायाः वा करणानि चत्वारि प्रमाणानि इति प्रसिद्धानि सन्ति। प्रमाणानां संख्याविषये भिन्नभिन्नदार्शनिकानां भिन्नं भिन्नं च मतं वर्तते। केचित् एकं केवलं प्रत्यक्षमेव प्रमाणं स्वीकुर्वन्ति तु कतिचित् 8 प्रमाणानि स्वीकुर्वन्ति। प्रमाणानां संख्याविषये विभिन्नदार्शनिकानां मतं प्रस्तूयते। चार्वाकाः प्रत्यक्षमेव, बौद्धाः वैशेषिकाश्च प्रत्यक्षम् अनुमानं च, सांख्ययौगिकाः प्रत्यक्षम् अनुमानं शब्दः च, नैयायिकाः प्रत्यक्षम् अनुमानम् उपमानं शब्दश्चेति, प्राभाकरमीमांसकाः प्रत्यक्षम् अनुमानम् उपमानं शब्दः अर्थापत्तिः चेति, वेदान्तिनः भाट्टमीमांसकाश्च प्रत्यक्षम् अनुमानम् उपमानं शब्दः अर्थापत्तिः अनुपलब्धिः चेति, पौराणिकाः प्रत्यक्षम् अनुमानम् उपमानं शब्दः अर्थापत्तिः अनुपलब्धिः ऐतिह्यं सम्भवं चेति। प्रमाणानां संख्याविषये दर्शनमीमांसायाः निम्नलिखितः श्लोकः प्रसिद्धः वर्तते। तद्यथा प्रत्यक्षमात्रं चार्वाका बौद्धा वैशेषिकाद्वयं सांख्यायोगास्त्रयं चैव न्याये चैव चतुष्टयं पञ्च प्राभाकरा भाट्टास्तथा वेदान्तिनश्च षट् पौराणिकास्तथा चाष्टौ प्रमाणान्यत्र मन्वते। एतेषां प्रत्यक्षादीनां संक्षिप्तः परिचयः अत्र प्रस्तूयते। प्रत्यक्षज्ञानस्य करणं प्रत्यक्षप्रमाणं वर्तते। अर्थात् प्रत्यक्षज्ञानस्य ग्रहणे यत् असाधारणं कारणं भवति तदेव प्रत्यक्षप्रमाणं भवति। श्रीमद् अन्नंभट्टेन तर्कसंग्रहे प्रत्यक्षप्रमाणम् इत्थं परिभाषितम्। इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् इति। अर्थात् इन्द्रियाणां चक्षुरादीनां पदार्थानां घटादीनां च सन्निकर्षात् यत् ज्ञानमुत्पद्यते तत् प्रत्यक्षमिति कथ्यते। अस्य प्रत्यक्षस्य ज्ञानस्य कारणम् अर्थात् असाधारणं कारणं प्रत्यक्षप्रमाणं वर्तते। अनुमानम् अनुमितिकरणम् अनुमानम् अर्थात् अनुमितिज्ञानस्य कारणम् असाधारण अनुमितिज्ञानस्य कारणम् अर्थात् असाधारणकारणम् अनुमानं वर्तते। वाक्स्यायनेन अनुमानशब्दस्य अर्थः नितेन लिङ्गेन अर्थस्य अनुपश्चात् मानम् अनुमानम् इति कृतः। अर्थात् प्रत्यक्षप्रमाणेन ज्ञातस्य लिङ्गस्य आधारेण अर्थस्य पश्चात् मानम् अनुमानम् इति कथ्यते। तज्जन्यम् अनुमितिज्ञानं भवति। यथा अग्नेः ज्ञानं धूमस्य ज्ञानात् परमेव भवति, अतः तदग्निज्ञानम् अनुमितिरूपं वर्तते। अत्र धूमः लिङ्गम्, अग्निः च अर्थः। तेन धूमरूपलिङ्गस्य ज्ञानात् परमेव अर्थरूप अग्नेः ज्ञानं भवति। तच्च ज्ञानम् अनुमितिरूपं वर्तते। अर्थात्
अनुमानप्रमाणस्य फलरूपम् अनुमितिज्ञानं वर्तते। अतः वक्तुं शक्यते यत् अनुमानं साधनं वर्तते, अनुमितिश्च तस्य फलमिति। अनुमितिज्ञानं शास्त्रेषु परामर्शजन्यं मतं वर्तते। अर्थात् अनुमानद्वारा अनुमितिपर्यन्तं प्राप्तेः या प्रक्रिया वर्तते सा एव प्रक्रिया परामर्शः इति कथ्यते। यथोक्तं तर्कसङ्ग्रहे परामर्शजन्यं ज्ञानम् अनुमितिः। यथा वह्निव्याप्य धूमवान् अयं पर्वतः इति ज्ञानं परामर्शः, तज्जन्यं पर्वतो वह्निमान् इति ज्ञानम् अनुमितिः। अर्थात् अनुमितिज्ञानं परामर्शात् उत्पद्यते। परामर्शः नाम व्याप्तिविशिष्टपक्षधर्मताज्ञानं परामर्शः। अर्थात् परामर्शज्ञानस्य अंशद्वयं वर्तते। एकः अंशः व्याप्तिः, द्वितीयश्च अंशः पक्षधर्मता। यथा वह्निव्याप्य धूमवान् अयं पर्वतः इत्यस्य परामर्शज्ञानस्य वह्निव्याप्य इत्यनेन अंशेन व्याप्तिः, धूमवान् अयं पर्वतः इत्यनेन च अंशेन पर्वतरूपपक्षे धूमस्य अस्तित्वस्य सूचना प्राप्यते। इयमेव पक्षधर्मता कथ्यते। अनुमानप्रमाणस्य भेदद्वयं वर्तते, परार्थानुमानं स्वार्थानुमानं चेति। परार्थानुमानाय प्रतिज्ञाहेतु उदाहरणम् उपनयः निगमनं चेति पञ्चावयवाः सन्ति। उपमानम् उपमितिकरणम् उपमानमिति। अर्थात् उपमितिज्ञानस्य करणम् असाधारणं कारणम् उपमानप्रमाणं भवति। संज्ञासंज्ञिसम्बन्धज्ञानम् उपमितिः इति कथ्यते। कस्यचित् पदार्थस्य वस्तुनः वा नाम संज्ञा इति। सः पदार्थः तत् वस्तु वा संज्ञी इति कथ्यते। एवं संज्ञावाचकः संज्ञी च वाच्यः भवति। अयं पदार्थः संज्ञी अस्य पदस्य संज्ञायाः वाच्यः अस्ति इति इदं ज्ञानम् उपमानम् उच्यते। यथा वनपशुविशेषः संज्ञी अस्ति, गवयः तस्य पशुविशेषस्य संज्ञा अस्ति। अतः अयं गवयपदवाच्यः इत्युच्यते। अर्थात् गवयशब्दः वाचकः, वनपशुविशेषश्च वाच्यः वर्तते। वाचकः शब्दः, वाच्यः अर्थः। अस्य वाच्यवाचकसम्बन्धस्य अर्थात् संज्ञा-संज्ञिसम्बन्धस्य प्रतीतिः एव उपमानप्रमाणस्य फलं वर्तते। अस्य ज्ञानस्य करणं सादृश्यज्ञानं वर्तते। अर्थात् सादृश्यज्ञानमेव उपमानं भवति। शब्दप्रमाणम् आप्तवाक्यं शब्दः इति। अर्थात् आप्तपुरुषस्य वाक्यमेव शब्दप्रमाणं कथ्यते। आप्तस्तु यथार्थवक्ता। अर्थात् यः यथार्थं वदति सः आप्तः इति उच्यते। उक्तं चापि वस्तुतत्त्वस्य कार्त्स्येन निश्चयवान् रागादिवशादपि नान्यथावादी पुरुषः आप्तः इति। अर्थात् यद्वस्तु यादृशमस्ति रागमोहादिवशादपि अन्यथा अनुक्त्वा तद्वस्तु यः तादृशमेव कथयति सः पुरुषः आप्तः इति कथ्यते। तस्य आप्तस्य पुरुषस्य वाक्यमेव शब्दप्रमाणं मन्यते। वाक्यं द्विविधं भवति, वैदिकं लौकिकं च। अर्थापत्तिः अनुपपद्यमाना
അനുപപദ്യമാന അർത്ഥദർശനാത് തദുപപാദകീഭൂത അർത്ഥാന്തരകൽപ്പനം അർത്ഥാപത്തിഃ. അർത്ഥാത് യത്ര കശ്ചിദപി അർത്ഥഃ ന ഉപപദ്യത്തെ തത്ര തമർത്ഥം ദൃഷ്ട്വാ തസ്യ അർത്ഥസ്യ ഉപപാദകസ്യ അന്യസ്യ അർത്ഥസ്യ കൽപ്പനാ അർത്ഥാപത്തിഃ ഇതി കഥ്യത്തെ. യഥാ പീനഃ സ്ഥൂലഃ ദേവദത്തഃ ദിവാ ന ഭുങ്ക്തേ. ഏതദ് വാക്യശ്രവണേന ദർശനേന വാ ദേവദത്തഃ രാത്രौ ഭോജനം കരോതി ഇത്യർത്ഥാന്തരസ്യ കൽപ്പന ക്രിയത്തെ. യതോ ഹി ദിവസേ അഭുഞ്ജാനഃ ജനഃ രാത്രിഭോജനം വിനാ പീനഃ അർത്ഥാത് സ്ഥൂലഃ ഭവിതും നാർഹതി. അതഃ പീനത്വ അന്യഥാ അനുപപത്തി പ്രസൂത അർത്ഥാപത്തിരേവ രാത്രിഭോജനെ പ്രമാണം വർത്തത്തെ. പ്രമാണമിദം വേദാന്തിഭിः മീമാംസകൈः പ്രഭാകരൈः ഭാട്ടമതൈശ്ച സ്വീക്രിയത്തെ. അനുപലബ്ധിः അർത്ഥാത് അഭാവः. ഉപലബ്ധേः അഭാവः അനുപലബ്ധിः ഇതി. യഥാ ഘടസ്യ ഉപലബ്ധേः അഭാവേ ഘടസ്യ അഭാവः അനുപലബ്ധിः वा നിശ്ചീയത്തെ. ഇത്തം അനുപലബ്ധിപ്രമാണേന ഘടാദീനാം അഭാവः അനുപലബ്ധിः वा ഗൃഹ്യത്തെ. ഇദമപി പ്രമാണം വേദാന്തിഭിः തത്ര ഭാട്ടമീമാംസകൈരേവ സ്വീക്രിയത്തെ ന തു നൈയായികൈः ഇതി. ഏവം പ്രമാണവിചാരः സമാപ്തः. ധന്യവാദः.